कृपया वीडियो आडल वीडियो लैक् शेर तस्य भक्तिशक्ति चनेल सब्स्क्रैब् नी का पूर्वं धर्मसुतास्तपावनगता सन्तर्जिता जिष्णुं विष्णुं नित्यशम्भुं भजन् तेनावधि तत्रोल्खामुखमुख्यदैत्यनिवहम् अत्वामणिं मल्लकं देवः प्रेमपुरेथितो वतु वसन् लिङ्गं द्वयात्मार्थता पूर्वं धर्मसुतास्तपनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुं नित्यशम्भुं भजन् तेनावतीर्यक्षितौ तत्रोल्कामुखमुख्य दैत्यनिवहम् अत्वा मणिं मल्लकम् देवः प्रेमपुरेथितोऽवतु वसन् लिङ्गं द्वयात्मार्थता पूर्वं धर्मसुतास्तपवनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुं नित्यशम्भुं भजन् तेनावतीर्यक्षितौ तत्रोल्खामुखमुख्यदैत्यनिवहम् अत्वा मणिं मल्लकम् देवः प्रेमपुरेथितोऽवतु वसन् लिङ्गं द्वयात्मार्थदा पूर्वं धर्मसुतास्तपनगता मल्लेन सन्तर्जिता विष्णुं विष्णुं नित्यशम्भुं भजन् तेनावधीर्यक्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहम् अत्वामणिं मल्लकं देवः प्रेमपुरेथितो वसन् लिङ्गं द्वयात्मार्थत पूर्वं धर्मसुतास्तपवनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुं नित्यशम्भुं भजन् तेनावतीर्यक्षितौ तत्रोल्खामुखमुख्य दैत्यनिवहम् अत्वामणिं मल्लकम् देवः प्रेमपुरेथितो मतु वसन् लिङ्गं द्वयात्मार्थत पूर्वं धर्मसुतास्तप्लवनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुं नित्यशम्भुं भजन् तेनावधिर्यक्षितौ तत्रोल्खामुखमुख्यदैत्यनिवहम् अत्वा मणिं मल्लकम् देवः प्रेम वसन् लिङ्गं द्वयात्मार्थता पूर्वं धर्मसुतास्तपनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुं नित्यशम्भुं भजन् तेनावतीर्यक्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहम् अत्वा मणिं मल्लकम् देवः प्रेमपुरेथितोऽवतु वसन् लिङ्गं द्वयात्मार्थत पूर्वं धर्मसुतास्तप्लवनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुं दीत्यशम्भुं भजन् तेनावतीर्यक्षितौ तत्रोल्कामुखमुख्यदैत्यनिवहम् मणिं मल्लकम् देवः प्रेमपुरेथितो वतु वसन् लिंगं द्वयात्मार्थदा पूर्वं धर्मसुतास्तपावनगता मल्लेन सन्तर्जिता जिष्णुम् विष्णुं नित्यशम्भुं भजन् तेनावतीर्यक्षितौ तत्रौल्खामुखमुख्यदैत्यनिवहम् अद्वामणिं मल्लकम् देवः प्रेमकुरेथितो वतु वसन् लिङ्गं द्वयात्मार्थता पूर्वं धर्मसुतास्तपवनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुं तित्यशम्भुं भजन् तेनावतीर्यक्षितौ तत्रोल्कामुखमुख्य दैत्यनिवहम् अत्वा मणिं मल्लकम् देवः प्रेमपुरे वतु वसन् पूर्वं धर्मसुतास्तपनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुं नित्यशं भजन् तेनावथीर्यक्षितौ तत्रोल्खामुखमुख्यदैत्यनिवहम् अत्वा मणिं मल्लकम् देवः प्रेमपुरेथितो मतु वसन् लिङ्गं द्वयात्मार्थदा पूर्वं धर्मसुतास्तपनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुं नित्यशम्भुं भजन् तेनावधिर्यक्षितौ तत्रोल्खामुखमुख्यदैत्यनिवहम् अत्वा मणिं मल्लकं देवः प्रेमपुरेथितो वसन् लिङ्गं